जय जय श्री सीताराम, जय बजरंगबली महाराज। प्रिय भक्तों, आप सभी का हमारे YouTube channel पर स्वागत है। प्रिय भक्तों, यदि आपकी कोई भी इच्छा व मनोकामना बहुत दिनों से पूरी नहीं हो रही है, आप दिन रात दुखी व परेशान रहते हैं, हर काम बनते बनते बिगड़ जाता है, हर जगह जाकर देख चुके, परेशानियों से निकलने का कोई मार्ग नहीं दिख रहा है, तो आज से हम आप सभी के लिए लेकर आया हूं प्रभु श्री हनुमान जी महाराज जी का एक अद्भुत व चमत्कारी सिद्ध मंत्र, जिसे यदि आपने दिन में एक बार जब भी समय मिले प्रभु श्री हनुमान जी महाराज का ध्यान करके जप करेंगे या फिर सच्चे मन से पूरा सुन भी लेंगे, तो आपको तत्काल प्रभाव व चमत्कार देखने को मिलेगा। प्रिय भक्तों, यदि आप प्रभु श्री हनुमान जी महाराज पर पूरा भरोसा करके इस महाशक्तिशाली मंत्र का जप करते हैं या फिर पूरा सुन भी लेते हैं, तो यकीन मानिए मंत्र खत्म होने से पहले कोई ना कोई खुशखबरी अवश्य मिलेगी। अगर आप लगातार इस महामंत्र का सच्चे मन से सुनने मात्र से ही प्रभु जी की कृपा से दुर्भाग्य भी सौभाग्य में बदल जाएगा, बड़ी से बड़ी इच्छा और मनोकामना पूरी हो जाएगी। प्रिय भक्तों, दिन में या रात में आपको जब भी समय मिले तो 2 मिनट निकालकर इस सिद्ध मंत्र को 108 बार या 51 बार पूरा सुने। प्रभु जी की शीघ्र ही कृपा होगी, जिसे जन्म जन्मांतर की गरीबी खत्म होने के साथ साथ जीवन के सभी दुख दर्द, भय, संकट व अंधकार हमेशा के लिए समाप्त हो जाएगा और आपके जीवन में सुख ही सुख होगा। प्रिय भक्तों, अगर आप हमारे चैनल पर नए होइएगा तो चैनल को सब्सक्राइब करके कमेंट में जय श्री राम, जय बजरंगबली लिखकर अपनी हाजिरी अवश्य लगा दीजिएगा। आइए बिना देर किए हुए इस महाशक्तिशाली मंत्र को जानें। मंत्र है ओम श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमस्तुते। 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 ओम श्री वज्रदेहाय राम भक्ताय। भक्ताय वायुपुत्राय नमस्तुते। ओम श्री वज्रदेहाय राम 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 भक्ताय वायुपुत्राय नमस्तुते। ओम श्री वज्रदेहाय।